श्री गणेशाय नमः। अथ श्री हनुमतिस्तोत्रम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः। सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशो अर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशो अर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां व्यासतीर्थयतीन्द्रेण पूजितां प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशो अर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतां रामस्य सुखदां च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्ता कुण्डलादिविभूषितां। सर्वदाभीष्टदातारं शतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभां। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्।